जयकारा भेरुनाथ महाराज की जय हो। अथ अग्नेर्मध्यभागे राजराजेश्वरं श्री बटुकभैरवनाथं ध्यायामि आवाहयामि। ॐ ह्रीं बटुकाय नमः आसनं कल्पयामि स्वाहा। ॐ ह्रीं बटुकाय नमः पाद्यमर्घ्यमाचमनीयं स्नानं कल्पयामि स्वाहा। ॐ ह्रीं बटुकाय नमः वस्त्रम् उत्तरीयमुपवीतमाभरणं कल्पयामि स्वाहा। ॐ ह्रीं बटुकाय नमः गन्धमक्षतं पुष्पं समर्पयामि स्वाहा। ॐ ह्रीं बटुकाय नमः धूपदीपं कल्पयामि स्वाहा। ॐ ह्रीं बटुकाय नमः नैवेद्यं ऋतुफलं समर्पयामि स्वाहा। ॐ ह्रीं बटुकाय नमः सकलोपचारार्थे प्रार्थनापूर्वकं ताम्बूलं समर्पयामि स्वाहा। भक्त्या नमामि बटुकं तरुणं त्रिनेत्रं कामप्रदान् वरकपालत्रिशूलदण्डान् भक्तार्तिनाशकरणे दत्तं करे सुतं कौस्तुभाभरणभूषितदिव्यदेहं तीक्ष्णदंशमहाकायकल्पान्तदहनो भैरवाय नमस्तुभिमणिज्ञां दत्मरसीं करकलितकपाल कुण्डली दण्डपाणि तरुणनीलवर्णो व्यालयज्ञोपवीति कृत्समे सपर्या विघ्नविच्छित्ते हेतुर्देति बटुकनाथ सिद्धित साधकानां वन्दे बालं स्फटिकसदृशं कुण्डलोद्भासि वक्त्रं दिव्या कल्पयनौमणिमयि किङ्किणीनूपुराढ्यं दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रमस्ताग्राभ्यां बटुकमणिशं शूलदण्डौ ददानं उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गरागस्रजं स्मेरास्यं वरदं कपालमभयं शूलं ददानं करैनीलग्रीवमुदारभूषणगणं सीतां सुगण्डोत्पलं बन्धुकारुणवाससं भयहरं वन्दे महाभैरवं ध्यात्वा नीलाद्रिकान्तं शशि सकलधरं मुण्डमाला महेशं दिग्भस्त्रं पिङ्गकेशं डमरुमतक्षुणीं खड्गशूलाभियानि नागं घण्टां कपालकरसरसिरुहै बिभ्रतीं भीमदंष्ट्रं सर्पाकल्पं त्रिनेत्रं मणिमयविलसत्किङ्किणीनूपुराढ्यं पीतवर्णं चतुर्बाहुं त्रिनेत्रं पीतवाससमक्षयस्वर्णमाणिक्यं तडित्पूरितपात्रकमभिलसितं महाशूलं तोमरं चामरद्वयं सर्वाभरणसम्पन्नं मुक्ताहारोपशोभितं मदोन्मत्तं सुखासीनं भक्तानां च वरप्रदं सन्ततं चिन्तयेत् पश्यं भैरवं सर्वसिद्धिदं पारिजातद्रुमकान्तारस्थिते माणिक्यमण्डपे सिंहासनगतं ध्यायेत् भैरवं स्वर्णदायकं गाङ्गेयपात्रं डमरं त्रिशूलं वरं करैः सन्दधतं त्रिनेत्रं देव्यायितं दत्तसुवर्णवर्णं स्वर्णाकृतिं भैरवमाश्रयामि। स्वाहा। श्री बटुकभैरव देवताभ्यो इदं नमः। लक्ष्मी पूजन, महालक्ष्मी पूजन। ॐ ह्रीं बटुकाय आगच्छ आगच्छ ह्रीं स्वाहा स्वाहा। ॐ ह्रीं बटुकाय आगच्छ आगच्छ ह्रीं स्वाहा स्वाहा। ॐ ह्रीं बटुकाय आगच्छ आगच्छ ह्रीं स्वाहा स्वाहा। ॐ ह्रीं बं बटुकाय भैरवाय देवी पुत्राय दण्डधराय भक्ताभीष्टकराय वरदाय शङ्कराय भद्रङ्कराय भद्राकाराय महाराजाधिराजाय राजराजेश्वराय त्रैलोक्यनाथाय सर्वशत्रु संहारकारिणे महाश्मशानवासिने येहि प्रचंड प्रचंड कह कह बद बद गाते गाते स्वते जुं सुबीर ज्वल ज्वल प्रज्वल प्रज्वल प्रसन्नो भव प्रक्रम प्रक्रम सर्वलोकराजानां राजपुत्राणां तत्कलत्रमन्त्री ग्रामसहस्राणामेव समानीयानि परसैन्य बल विध्वंसे विध्वंसे ग्रासे ग्रासे आकाशमार्गे दिग्मार्गे पातालमार्गे स्वपराक्रमं दर्शे दर्शे सर्वदुष्ट प्रदुष्टान् शीघ्रं मर्दे मर्दे दण्डे दण्डे राम राम ह्रीं ह्रीं क्रौं क्रौं घोराय घोराय वीरवीरेश्वराय बटुकनाथाय महाप्रबोधरूपिणे सकललोकैकभर्त्रे सकललोकैककर्त्रे सकलनिगमकुत्याय आपदुन्मोचनाय बन्दिशृङ्खलात्रोटकाय परकृत्या प्रयोगनाशनाय परमसाम्भवाय भूतप्रेत पिशाच ब्रह्म राक्षसकुला निराकुलकारिणे सर्वोपद्रवारिणे धर्मार्थकाममोक्षबलदायिने द्वादशमूर्तये सहस्रमूर्तये आनन्दमूर्तये अनन्तमूर्तये द्विपञ्चाशत्स्वरूपिणे व्यापार प्रसारिणे नमोऽस्तु वरदायिने मम कार्याविश प्रविश प्रविश सर्वसिद्धिं कुरु कुरु स्वाहा स्वाहा। भयरहितकरणम् इति भैरवम्, जिनके नाम स्मरण से भय रहित हो जाता है, सभी भय नष्ट हो जाते हैं, उनका नाम क्या है? भैरव।